संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने जान लिया कि परितः के पहले द्वितीय विभक्ति होती है। इस पाठ में हम एक और संदर्भ जानेंगे जिसमें द्वितीय विभक्ति का प्रयोग होता है। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। पूर्वतन पाठे वयं द्वितीय विभक्ति प्रयोगान् ज्ञातवन्तः। परितः इत्यस्य शब्द प्रयोगे अपि द्वितीय विभक्तिः भवति इति वयं श्रुतवन्तः ज्ञातवन्तः च। अहं बिन्दुं लिखामि। बिन्दुं परितः वृत्तं लिखामि। बिन्दुं परितः वृत्तं लिखामि। सूर्यः सूर्यं परितः नक्षत्राणि भवन्ति। नटः नटं परितः अभिमानिनः भवन्ति। वैद्यः वैद्यं परितः अनुवैद्याः सन्ति। इदानीं वयम् एकम् अभ्यासं कुर्मः। अहं शब्दद्वयं वदामि, भवन्तः तद् वाक्यरूपेण वदन्तु। यथा सैनिकः शस्त्राणि। सैनिकं परितः शस्त्राणि सन्ति। अहं शब्दद्वयं वदामि, भवन्तः वाक्यरूपेण वदन्ति। कृषकः सस्यानि। मेषपालः मेषाः। गोपालः धेनवः। मित्रं सहायकाः। ज्ञानं जनाः। स्थालिका अन्नकणाः। नर्तकी दर्शकाः। कविः प्रशंसकाः। मुनिः शिष्याः। पशुः वत्साः। नेता चाटुकाराः। उत्तमम्। दाता याचकाः। अध्येता पुस्तकानि। इदानीं चित्रसहाय्येन एकम् अभ्यासं कुर्मः। पश्यन्तु, चित्रमस्ति। विद्यालयः उद्यानं। विद्यालयं परितः उद्यानम् अस्ति। वदन्ति वा? विद्यालयः उद्यानं। मन्दिरं जनाः। मधुरं पिपीलिकाः। ऋषिः शिष्याः। राजकुमारी सेविकाः। गृहं प्राकारः। अध्यापकः शिष्याः। भगिनी सख्यः।
माता पुत्री नृत्यति। मातरं परितः पुत्री नृत्यति। पुनः इदानीं वयम् एतेषां बहुवचन रूपाणि अपि जानीमः एव। यथा कृषकाः सस्यानि, कृषकान् परितः सस्यानि सन्ति। मेषपालाः मेषाः, मेषपालान् परितः मेषाः सन्ति। मित्राणि सहायकाः, मित्राणि परितः सहायकाः सन्ति। इदानीम् अहं शब्दद्वयं वदामि, भवन्तः बहुवचन रूपाणि उक्त्वा वाक्यं वदन्तु। यथा मित्राणि सहायकाः, मित्राणि परितः सहायकाः सन्ति। कवयः प्रशंसकाः, उत्तमम्। मुनयः शिष्याः, नेतारः चाटुकाराः, नेतारः नेत्रीन्, नेतारः चाटुकाराः। पुनः वदन्ति वा? इदानीम् अन्यप्रकारेण एकम् अभ्यासं कुर्मः। अत्र एकवचनरूपाणि अपि सन्ति, बहुवचनरूपाणि अपि सन्ति। अहम् एकम् उदाहरणं वदामि, अनन्तरं भवन्तः वदन्तु। देवालयः प्राकारः, देवालयं परितः प्राकारः अस्ति। वदन्ति वा? एतत् देवालयः प्राकारः, देवालयं परितः प्राकारः अस्ति। विद्यालयः क्रीडाङ्गणं, विद्यालयं परितः क्रीडाङ्गणम् अस्ति। चन्द्रः मेघाः, चन्द्रं परितः मेघाः सन्ति। शर्करा पिपीलिकाः, शर्करां परितः पिपीलिकाः सन्ति। अध्यापकाः छात्राः, अध्यापकान् परितः छात्राः सन्ति। अध्यापकान् परितः छात्राः सन्ति। पुनः एकवारं वदन्ति वा? अध्यापकान् परितः छात्राः सन्ति। अध्यापिकाः बालिकाः, अध्यापिकाः परितः बालिकाः सन्ति। दीपाः कीटाः, दीपाः परितः कीटाः सन्ति। पुष्पाणि भ्रमराः, पुष्पाणि परितः भ्रमराः सन्ति। इदानीं परितः शब्दम् उपयुज्य वाक्यानि वदामः। स्वयं रचयन्ति। आरम्भे भवान् वदति। क्रीडाङ्गणं परितः सस्यानि सन्ति। क्रीडाङ्गणं परितः सस्यानि सन्ति। पुनः क्रीडाङ्गणं परितः सस्यानि सन्ति। उत्तमं। भवान् ग्रामं परितः अरण्यानि सन्ति। बहु समीचीनं। विद्यालयं परितः प्राकारः अस्ति। शिवलिङ्गं परितः प्रदक्षिणं करोति। भवती वदति वा? चोरान् परितः आरक्षकाः सन्ति। चन्द्रं परितः नक्षत्राणि सन्ति। गृहं परितः वृक्षाः सन्ति। समीचीनं। मांसं परितः काकाः सन्ति। श्मशानं परितः भूताः सन्ति। उत्तमं। तुलसीं परितः दीपाः सन्ति। देवान् परितः भक्ताः प्रदक्षिणं कुर्वन्ति। इदानीं वयं कतिचन दृश्यानि पश्यामः। इदानीम् एकां क्रीडां क्रीडामः। भवन्तः सर्वेपि विदिशां परितः धावन्तु। जयतु जयतु संस्कृतभाषा, बालकस्य भाषा संस्कृतभाषा, विश्वस्य भाषा संस्कृतभाषा। जयतु जयतु
सर्वेपि जाह्नवीं परितः नृत्यन्तु। बालाः शम्भुः तत्र अस्ति, शम्भुः पठन्नस्ति। भवन्तः तत्र गत्वा शम्भुं परितः उपविशन्तु। अस्तु वा? अस्तु। शीघ्रं धावन्तु। अहं दृश्यमुद्दिश्य प्रश्नं करोमि, भवन्तः उत्तराणि वदन्ति। प्रश्नं करोमि वा? बालाः कां परितः धावन्ति? बालाः कां परितः नृत्यन्ते? बालाः कं परितः उपविशन्ति? इदानीं वयमेकम् अन्यम् अंशं ज्ञास्यामः। अहम् एकं वृक्षं लिखामि। वृक्षः अस्ति। इदानीं रेखाः लिखामि। वृक्षः अस्ति। वृक्षम् उभयतः रेखां लिखितवान्। वृक्षम् उभयतः रेखाः लिखितवान्। सरस्वती अस्ति। पुस्तकानि सन्ति। सरस्वतीम् उभयतः पुस्तकानि सन्ति। सरस्वतीम् उभयतः पुस्तकानि सन्ति। भवतः नाम किं? मम नाम पवनकुमारः। अत्र आगच्छतु। भवतः नाम किं? मम नाम पृथ्वी। भवान् अपि आगच्छतु। भवती, भवत्याः नाम किं? मम नाम श्रुतिः। भवती अपि आगच्छतु। अत्र तिष्ठतु। श्रुतिः अस्ति। श्रुतिः मध्ये अस्ति, बालकौ स्तः। श्रुतिम् उभयतः बालकौ स्तः। श्रुतिम् उभयतः बालकौ स्तः। इदानीं चित्राणां सहायेन अभ्यासं कुर्मः। मार्गः अस्ति, दीपाः सन्ति। मार्गम् उभयतः दीपाः सन्ति। वदन्ति वा? मार्गः अस्ति, दीपाः सन्ति। उत्तमम्। माता अस्ति, पुत्राः सन्ति। गृहमस्ति, वृक्षाः सन्ति। देवी अस्ति, सेवकौ स्तः। इदानीम् अन्यप्रकारेण वाक्यानि वदामः। अत्र कल्पना करणीया। महाचोरः अस्ति, आरक्षकाः सन्ति। महाचोरः, आरक्षकाः। महाचोरम् उभयतः आरक्षकाः सन्ति। अहं शब्दद्वयं वदामि, भवन्तः महाचोरम् उभयतः आरक्षकाः सन्ति एवं वदन्तु। महाचोरः, आरक्षकाः।
महाशोरम् उभयतः आवश्यकाः सन्ति। सख्यः लता सख्यः लताम् उभयतः सख्यः सन्ति। अध्यापकः छात्राः अध्यापकम् उभयतः छात्राः सन्ति। वस्त्रापणः धान्यापणाः वस्त्रापणम् उभयतः धान्यापणाः सन्ति। द्वारं वृक्षाः द्वारम् उभयतः वृक्षाः सन्ति। भवनम् आपणाः भवनम् उभयतः आपणाः सन्ति। उत्पीठिका आसन्दाः उत्पीठिकाम् उभयतः आसन्दाः सन्ति। देवः भक्ताः देवम् उभयतः भक्ताः सन्ति। लक्ष्मीः गजाः लक्ष्मीम् उभयतः गजाः सन्ति। वृद्धः कर्मकराः वृद्धम् उभयतः कर्मकराः सन्ति। उभयता एक अव्यय है जिसका अर्थ है दोनों तरफ। जब इसका प्रयोग होता है तब उसके पहले द्वितीय विभक्ति का प्रयोग करना चाहिए। जैसे वृक्षम उभयतः रेखाः लिखितवान्, सरस्वतीम् उभयतः पुस्तकानि सन्ति। इदानीम् एकं सुभाषितं शृणुमः। अनेकशास्त्रं बहुवेदितव्यम्, अनेकशास्त्रं बहुवेदितव्यम्, अल्पश्च कालो बहवश्च विघ्नाः, अल्पश्च कालो बहवश्च विघ्नाः, यत्सारभूतं तदुपासितव्यम्, यत्सारभूतं तदुपासितव्यम्, हंसो यथा क्षीरम् इवाम्बुमद्यात्, हंसो यथा क्षीरम् इवाम्बुमद्यात्, अनेकशास्त्रं बहुवेदितव्यम्, अल्पश्च कालो बहवश्च विघ्नाः, यत्सारभूतं तदुपासितव्यम्, हंसो यथा क्षीरम् इवाम्बुमद्यात्, हंसो यथा क्षीरम् इवाम्बुमद्यात्, सुभाषितस्य आशयः एवमस्ति। लोके बहूनि शास्त्राणि सन्ति। धर्मशास्त्रं, न्यायशास्त्रं, नीतिशास्त्रं, संगीतशास्त्रम् इत्यादीनि बहूनि साहित्यानि सन्ति। अनेकाः विद्याः सन्ति। तत्रापि एकैकस्मिन् अपि शास्त्रे बहु ज्ञातव्यम् अस्ति। अस्माकं जीवनकालः अत्यन्तम् अल्पः। तत्रापि बहवः विघ्नाः आयान्ति।
एवं सति अस्माभिः किं करणीयम्? सुभाषितकारः वदति यद् सारभूतं तत्त्वमस्ति तद् केवलं ग्राह्यम्, अस्माभिः तस्यैव केवलम् उपासना करणीया। यथा हंसः जलमध्यात् केवलं क्षीरं स्वीकरोति, जलं परित्यजति, तथैव बुद्धिमद्भिः अस्माभिः केवलं सारभूतं ग्रहीतव्यम् इति। सुभाषित का अर्थ शास्त्र अनंत है, विद्या अनेकों प्रकार की है, किंतु जीवन काल छोटा है और बाधाएं अनेक है, इसलिए जो सार है वही ग्रहण करना चाहिए। जैसे हंस दूध और पानी में से दूध पीता है, पानी छोड़ देता है। अहम् इदानीम् एकां कथां वदामि, भवन्तः सावधानेन शृण्वन्तु। पुराकाले एकः राजा आसीत्। सः दयालुः धर्मिष्ठः च। एकदा एकः पथिकः पञ्जरे निबद्धं शुकं गृहीत्वा तत् नगरम् आगतवान्। सः स्वस्य शुकस्य महिमानं वर्णयन् एकस्यां वीथ्याम् अटति स्म। राजभटाः तं दृष्टवन्तः। तं पथिकं गृहीत्वा राज्ञः समीपम् आनीतवन्तः। तस्य सर्वं वृत्तान्तं निवेदितवन्तः। तदा राजा कौतुकेन दृष्टवान्। यदा राजा पृच्छति एषः शुकः किं भाषणे समर्थः, तदा पथिकः वदति न केवलम् एषः मम शुकः भाषणे समर्थः, अपितु एषः भवतः मुखलक्षणं दृष्ट्वा भावी वृत्तान्तम् अपि वक्तुं शक्नोति। तर्हि मम मुखलक्षणं दृष्ट्वा किञ्चित् वक्तुं वदतु शुकम् इति पथिकं राजा आदिष्टवान्। पथिकः पञ्जरम् उद्घाटितवान्। शुकः राज्ञः समीपं गत्वा मुखं दृष्ट्वा अवदत्, भवतः राज्ये शत्रूणाम् आक्रमणं भविष्यति। राजा आश्चर्यचकितः, यतः कतिचन गुप्तचराः राजानं दिनद्वयात् पूर्वमेव सूचितवन्तः आसन् यत् भवतः राज्ये शत्रूणाम् आक्रमणं भविष्यति। तदा राजा पुनः शुकं पृच्छति, मित्र, भवान् अस्वतन्त्रतया एव जीवनं करोति, भवतः बान्धवाः सुहृदः वा न सन्ति, भवतः स्वामी सर्वदा पञ्जरे तु न स्थापयति, अतः भवान् किमर्थं बहिः न पलायते? तदा शुकः वदति, मम स्वामी माम् अतीव प्रीणाति, अहं कृतघ्नः न, अहम् अत्र असन्तुष्टः अपि न। यदि अहम् इतः पलायनं करिष्यामि तर्हि तेन स्वामिना पुनः अन्यः शुकः अन्वेष्टव्यः, पुनः तस्मै शिक्षणं दातव्यम्, एवं तस्य बहवः क्लेशाः भविष्यन्ति। अतः अहं स्वामिनं त्यक्त्वा गन्तुं न इच्छामि। शुकस्य एतादृशं वचनं श्रुत्वा राजा नितरां सन्तुष्टः। राजा तस्मै स्वामिने उद्योगं दत्त्वा तं शुकं बन्धन विमुक्तं कृतवान्। अनन्तरदिने राजा उद्याने विहरन् आसीत्। तदा सः शुकः पुनः आगतवान्। राजानं वदति, अहं भवन्तं मम स्वामिनं च विस्मर्तुं न शक्नोमि,
अतः अहं प्रतिदिनम् अत्र आगत्य वार्तालापं कृत्वा गमिष्यामि। एवं श्रुत्वा राजा शुकं गृहीत्वा तं वात्सल्येन लालितवान्। कथायाः आशयं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।